कथं नाम्नां सहस्रं स्वं गणेश उपदिष्टवान्। शिवायैतन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच देव एवं पुरा रातिः पुरत्रयजयोद्यमे अनर्चनाद्गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धाय ततस्तद्विघ्नकारणम् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपायम् अपृच्छत् अपराजितः। सन्तुष्टः पूजया शम्भो महागणपतिः स्वयं सर्वविघ्नैकहरणम् सर्वकामफलप्रदम्। ततस्तस्मै सर्वनाम्नां सहस्रमिदमब्रवीत्। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आमोदो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भो लम्बकर्णो महाबलः नन्दनो लम्पटो भीरो मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषिकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नो तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रो शालकः संहितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशानो भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणिः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपति निधिप्रियपतिप्रियः हिरण्मयपुरान्धस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलो पूषदन्तभित् उमाङ्गकेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीपादाहत्याजितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनश्रयः पीताम्बरः खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेव स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुः कोपघ्नो शम्भुहास्य भूः शम्भुतेजा शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुत्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योमभालसत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषो ज्ञर्कसोमधृक् गिरीन्द्रैकरदो धर्मा धर्मोष्ठः सामबृंहितः ग्रहषडशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्क घण्डो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीयकस्तारकानखः भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोत्कटः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्थ यक्ष गन्धर्व रक्ष किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्ग शैलोरुदस्रजानुगः पातालजङ्गो मुनिपात् कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूल हृदयानाननिश्चलः हृत्पद्मकर्णिकाशालि वियत्केलि सरोवरः सद्भक्तध्याननिगडो पूजावारी निवारितः प्रतापी काश्यपसुतो गणपो विष्टपी बली यशस्वी धार्मिकः स्वोजा प्रथम प्रथमेश्वरः चिन्तामणिद्वीपपति कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थ रत्नसिंहासनाश्रयः तीव्राशिरोधृतपद ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्री भोगदाभूषितासनः सकामदायिनी पीठ स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नम् सत्या नित्यावतंसितः सविघ्ननाशिनी पीठ सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधार वह्निधामत्रयाश्रयः उन्नतप्रबदो गूढ गुल्फो संवृत्तपार्ष्णिकः पीनजङ्घश्लिष्ठजानु स्थूलोरुप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षि पीनवक्षा बृहद्भुजः पीनस्कन्दकम्बुकण्ठ लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्ग सव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारतुम्भाग्र रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्र सर्पयज्ञोपवीतवान् सर्पकोटीरकटक सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्ध सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधर रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकर रक्तताल्गोष्ठपल्लवः श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिर श्वेतश्यामरबीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्य सर्वकारणकारणम् सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्रीकम्बुधर विधृतालिसमुद्गकः मातुलिङ्गधरच्यूत कलिकाभृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथ विनायकरतिप्रियः महालक्ष्मी प्रियतम सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्ग दक्षिणो मा महेश्वरः महीवराह वामाङ्ग रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोद प्रमोदनः समेधित समृद्धश्री ऋद्धिसिद्धिप्रवर्तकः दत्त सौमुख्य सुमुख कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रि कृत्तदौर्मुख्य दुर्मुखः विघ्नसम्पल्लवोपघ्न सेवो निद्रमदद्रवः विघ्नकृन्निघ्नचरण द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयन ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्री अधिष्ठितवसुन्धरः वसुधारामदोन्नद्ध महाशङ्खनिधिप्रभुः। नमद्वसुमती मौलि महापद्मनिधि प्रभुः। सर्वसद्गुरु संसेव्य शोचिष्केश हृदाश्रयः ईशानमूर्धा देवेन्द्र शिखा पवननन्दनः। अग्रप्रत्यग्रनयन दिव्यास्राणाम् प्रयोगवित् ऐरावतादि सर्वाशा वारणावरणप्रियः। वज्राद्यस्त्रपरीवार गणचण्डसमाश्रयः जया जय परीवार विजया विजयावहः। अजिदार्चितपादाब्ज नित्या नित्यावतंसितः विलासिनीकृतोल्लास शौण्डी सौन्दर्यमण्डितः। अनन्दानन्द सुखद सुमङ्गल सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः। सुभगा संश्रितपद ललिता ललिताश्रयः कामिनी कामनः काममालिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दन श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्ज हुम्बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राण स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावास मधगूर्णितलोचनः। उच्चिष्टगण उच्चिष्ट गणेशो गणनायकः। सार्वकालिक संसिद्धि नित्यशैवो दिगम्बरः। अनपायोऽनन्तदृष्टि अप्रमेयो जरामरः। अनाविलो प्रतिरथो ह्यच्युतोऽमृतमक्षरम्। अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयोमलः। अमोघसिद्धिरद्वैतम् अघोरो प्रमिताननः। अनाकारोऽब्धिभूम्यग्नि बलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आघुकेतन आशा पूरकाखुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्री इक्षुचापनिषेवितः। इन्द्रगोपसमानश्री इन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः। इद्मप्रिय इडाभाग इराधामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईतिह। ईषणात्रयकल्पान्त ईहामात्रविवर्जितः। उपेन्द्र उडुभृन्मौलि उण्डेरकबलिप्रियः। उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणीः। ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः। ऋग्यजुस्सामसम्भूति ऋद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभ ऋणत्रयविमोचकः। लुप्तविघ्नस्वभक्तानाम् लुप्तशक्तिः सुरद्विषाम्। लुप्तश्रीर्विमुखार्चानाम् लूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एधिताखिल दैत्यश्री एधिताखिल संश्रयः। ऐश्वर्यनिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य धुर्योन्नत्यनिस्वनः। अङ्कुशः सुरनागानाम् अङ्कुशः सुरविद्विषाम्। असमस्तविसर्गान्त पदेषु परिकीर्तितः। कमण्डलुधरः कल्प कपर्धी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकार कूष्माण्डगणनायकः। कारुण्यदेहः कपिल कथकः कटिसूत्रभृत्। खर्व खड्गप्रियः खड्ग। खान्तान्तश्चक्रनिर्मलः खड्वाङ्गशृङ्गनिलय खड्वाङ्गी खदुरासदः गुणाढ्यो गहनोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाभ्यस्त गुरुगम्यो गुरोर्गुरुः घण्टाघर्गरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरसुहृत् चण्डीशश्चण्डविक्रमः चराचरपतिश्चिन्दा मणिचर्वणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झल्लोल्लसद्धान झङ्कारि भ्रमराकुलः टङ्कारस्फार सम्राव टङ्कारि मणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डो डागिनीश डामरो डिण्डिमप्रियः ढक्कानिनादमुदित डौको डुण्डिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थान तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभव दण्डभृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमानो दैत्यवारणदारणः दंष्ट्रालग्नद्विपघट देवार्थनृगजाकृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्दो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदम् परात्परः पशुपति पशुपाशविमोचकः पूर्णानन्दः परानन्द पुराणपुरुषोत्तमः पद्मप्रसन्ननयन प्रणदाज्ञानमोचनः प्रमाणप्रत्ययातीत प्रणदार्तिनिवारणः फलहस्तफणिपदि फेत्कारफाणितप्रियः बाणार्चिताङ्घ्रियुगल बालकेलिकुतूहली ब्रह्म ब्रह्मार्चितपद ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्रचीत्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीक भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोग दाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः मेखलावान् मन्दगति मतिमत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञ गोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदन वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षु विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विश्वबन्धन विष्कम्भ। आधारो विश्वेश्वरप्रभुः। शब्दब्रह्मशमप्राप्य शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलय शरण्यः शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञ सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीड सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भ सदसद्व्यक्तिदायकः। साक्षी समुद्रमथन स्वसंवेद्य स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्प सामगानरतः सुखी। हंसो हस्ति पिशाचीशो हवनं हव्यकव्यभुक् हव्यो हुतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपक्षमा भर्ता क्षमा परपरायणः क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः। धर्मप्रदोऽर्थदः काम दाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीर श्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भ दोषः पुत्रपौत्रदः। मेधादकीर्तिदः शोक हारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः लवस्रुटिकलाकाष्ठा निमेषस्तत्परक्षणः। घटीमुहूर्तम् प्रहरो दिवानक्तमहर्निशम् पक्षो मासोऽयनं वर्षम् युगम् कल्पो महालयः। राशिस्तारातिथिर्योगो वारकर्णमंशकम् लग्नम् होराकालचक्रम् मेरुः सप्तर्षयो ध्रुवः। राहुम् मन्दः कविर्जीव बुधो भौमः शशीरविः। कालसृष्टिस्थितिर्विश्वम् स्थावरम् जङ्गमम् च यत् भूरापोऽग्निर्मरुद्व्योम अहम् कृति प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशापितरः सिद्धा यक्षा रक्षांसि किन्नराः। साध्या विद्याधरा भूता मनुष्या पशवः खगाः। समुद्रा सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योगः पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं सात्वतं पाञ्चरात्रकम्। शैवं पाशुपतं कालामुखं भैरवशासनम् शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सदसद्व्यक्तमव्यक्तं सचेतनमचेतनम् बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रौषट् वौषट् वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधः संविच्छमोऽयमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकानेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिकः। त्रिधा मातृकरस्रेत त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादि त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुर्चतुर्दन्त चतुरात्मा चतुर्मुखः। चतुर्विधोपायमय चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्ति परिवृत्ति प्रवर्तकः। चतुर्थी पूजन प्रीत चतुर्थी तिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्यकृत्। पञ्चाधार पञ्चवर्ण पञ्चाक्षरपरायणः। पञ्चताल पञ्चकर पञ्चप्रणवभावितः। पञ्चब्रह्ममयस्फूर्ति पञ्चावरणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाण पञ्चशिवात्मकः षट्कोणपीठ षट्चक्र धामा षड्ग्रन्थिभेदकः षडध्वध्वान्त विध्वंसी षडङ्गुलमहाह्रदः षण्मुख षण्मुखभ्राता षट्शक्ति परिवारितः षड्वैरिवर्ग विध्वंसी षडूर्मि भयभञ्जनः षट्तर्कदूर षट्कर्म निरतः षड्रसाश्रयः सप्तपाताळचरण सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुट सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखद सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्त होता सप्तस्वराश्रयः सप्ताब्धिकेलिकासार सप्तमातृनिषेवितः सप्तच्छन्दो मोदमद सप्तच्छन्दो मघप्रभुः अष्टमूर्ति ध्येयमूर्ति अष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभू अष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धश्री अष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्री अष्टमातृसमावृतः अष्टभैरवसेव्योष्ट वसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्ति अष्टद्रव्यः विप्रियः नवनागासनाध्यासी नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथ महानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिभिरुद्रै स्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्ड द्वादशान्तनिकेतनः त्रयोदशाभिधा भिन्न विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरद चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्य चतुर्दश जगत्प्रभुः साम पञ्चदश पञ्च दशी शीतांशु निर्मलः षोडशाधार निलय षोडश स्वरमातृकः षोडशान्तपदावास षोडशेन्दुकलात्मकः कला सप्तदशी सप्त दश सप्तदशाक्षरः अष्टादश द्वीपपति अष्टादश पुराणकृत् अष्टादशौषधी सृष्टि अष्टादश विधि स्मृतः अष्टादश लिपिव्यष्टि समष्टि ज्ञानकोविदः एकविंशः पुमानेक विंशत्यङ्गुलिपल्लवः चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्य पूरुषः सप्तविंशति तारेश सप्तविंशति योगकृत् द्वात्रिंशद्भैरवाधीश चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूति अष्टत्रिंशत्कलातनुः नमदेको न पञ्चाशत् मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तीश पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्ध योगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थ क्षेत्रभैरवभावनः चतुर्नवति मन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्तः शतधृति शतपत्रायतेक्षणः शतानीकः शतमघ शतधारावरायुधः सहस्रपत्रनिलय सहस्रफणभूषणः सहस्रशीर्षा पुरुष सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्य सहस्राक्षबलापहः दशसाहस्रफणभृत् फणिराजकृतासनः अष्टाशीतिसहस्राद्य महर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधार। लक्षाधारमनोमयः चतुर्लक्षजपप्रीत चतुर्लक्षप्रकाशितः चतुराशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाश कोटिचन्द्रांशु निर्मलः शिवाभवाद्युष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्र मन्त्रितावयवद्युतिः 33कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्री अनन्तानन्तसौख्यदः। इति वैनायकं नाम्नां सहस्रमिदमीरितम्। इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थं तस्य सकलम् ऐहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्ति सौभाग्यमतिरूपता सत्यं दया क्षमा शान्ति दाक्षिण्यं धर्मशीलता जगत्संयमनं विश्व संवादो वादपाटवम् सभा पाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता धनधान्याभिवृद्धिश्च सकृदस्य जपाद्भवेत्। वश्यं चतुर्विधं नृणां जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थं सदासस्तस्य जायते। धर्मार्थकाममोक्षाणाम् अनायासेन साधनम् शाकिनी डाकिनी रक्षो यक्षो रगभयापहम् साम्राज्यसुगतं चैव समस्तरिपुमर्दनम् समस्तकलहध्वंसि दग्धबीजप्ररोहणम् दुःस्वप्ननाशनम् क्रुद्ध स्वामि चित्तप्रसादनम् षट्कर्माष्टमहासिद्धि त्रिकालज्ञानसाधनम् परकृत्या प्रशमनम् परचक्रविमर्दनम् सङ्ग्रामरङ्गे सर्वेषाम् इदमेकम् जयावहम् सर्ववन्ध्यात्मदोषघ्नम् गर्भरक्षैककारणम् पठ्यते प्रत्यहं यत्र स्तोत्रम् गणपतेरिदम् देशे तत्र न दुर्भिक्षम् ईतयो दुरितानि च न तद्गृहम् जघाति श्री यत्रायम् पठ्यते स्तवः क्षयकुष्ठप्रमेहार्षो भगन्धरविषूचिकाः गुल्मम् प्लीहानमश्मानम् अतिसारम् महोदरम् कासम् श्वासमुदावर्तम् शूलशोभादिसम्भवम् शिरोरोगम् वमिम् हिक्काम् गण्डमालामरोचकम् वातपित्तकफद्वन्द्व त्रिदोषजनितज्वरम् आगन्तुम् विषमम् शीतम् उष्णम् चैकाहिकादिकम् इत्याद्युक्तमनुक्तम् वा रोगम् दोषादिसम्भवम् सहस्रनाम मन्त्रोऽयम् जपितव्यः शुभाप्तये महागणपते स्तोत्रम् सकामप्रजवन्निदम् इच्छितान् सकलान् भोगान् उपभुज्येह पार्थिवान् मनोरथफलैर्दिव्यै व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्र ब्रह्मशर्वादिसद्मसु कामरूपः कामगति कामतो विचरन्निह भुक्त्वा यथेप्सितान् भोगान् अभीष्टान् सह बन्धुभिः गणेशानुचरो भूत्वा महागणपते प्रियः नन्दीश्वरादिसानन्दी नन्दितः सकलैर्गणैः शिवाभ्याम् कृपया पुत्र निर्विशेषम् च लालितः शिवभक्तः पूर्णकाम गणेश्वरवरात् पुनः जातिस्मरो धर्मपर सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यम् भक्त्या विघ्नेश तत्परः योगसिद्धिम् पराम् प्राप्य ज्ञानवैराग्यसंस्थितः निरन्तरोदितानन्दे। परमानन्दसंविदि। विश्वोत्तीर्णे परे पारे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृतः। यो नामभिर्गुणेदेतै अर्चयेत् पूजयेन्नरः। राजानो वश्यतां यान्ति रिपवो यान्ति दासताम्। मन्त्राः सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयः। मूलमन्त्रादपि स्तोत्रम् इदं प्रियतरं मम। नभस्येमासि शुक्लायां चतुर्थ्यां मम जन्मनि। दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत्। अष्टद्रव्यैर्विशेषेण जुह्याद्भक्तिसंयुतः। तस्येप्सितानि सर्वाणि सिद्ध्यन्त्यत्र न संशयः। इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिनन्दितम्। इहामुत्र च सर्वेषां विश्वैश्वर्यप्रदायकम्। स्वच्छन्दचारिणापेश येनायं धार्यते स्तवः। स रक्ष्यते शिवोद्भूतै गणैरध्युष्टकोटिभिः। पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत्। तत्र सर्वोत्तमा लक्ष्मी सन्निधत्ते निरन्तरम्। दानैरशेषैरखिलैव्रतैश्च तीर्थैरशेषैरखिलैमघैश्च न तत्फलं विन्दति यद्गणेश सहस्रनाम्नां स्मरणेन सद्यः। एतन्नाम्नां सहस्रं पठति दिनमणौ प्रत्यहं प्रोज्जिहाने। सायं मध्यं दिने वा त्रिशवणमथवा सन्ततं वा जनो यः। स स्यात् ऐश्वर्यधुर्य प्रभवति च सतां कीर्तिमुच्चैस्तनोति। प्रत्यूहं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः। अकिञ्चनोऽपि मत्प्राप्ति चिन्तको नियताशनः। जपेत्तु चतुरो मासान् गणेशार्चन तत्परः। दरिद्रतां समुन्मूल्य सप्त जन्मानुगामपि लभते महतीं लक्ष्मीम् इत्याज्ञा पारमेश्वरी। आयुष्यं वीतरोगं कुलमति विमलं सम्पदश्चार्तदानाः। कीर्तिर्नित्यावदाता भणितिरभिनवा कान्तिरव्यादिभव्या। पुत्रा सन्तः कळत्रं गुणवदभिमतम् यद्यदेतच्च सत्यम्। नित्यं यस्तोत्रमेतत् पठति गणपतेः तस्य हस्ते समस्तम्।